शुक्रेण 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 देवदीद्यत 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 शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा अग्ने कृत्वा अग्ने कृत्वा अग्ने कृत्वा अग्ने कृत्वा अग्ने कृत्वा क्रतुगुम्रनो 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 अग्ने कृत्वा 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 क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुम्रनो
शुक्रेण देवदीज्यत अग्ने कृत्वा क्रतुगुं रनो शुक्रेण देवदीज्यत अग्ने कृत्वा क्रतुगुं रनो यत्ते पवित्र यत्ते पवित्र यत्ते पवित्र यत्ते पवित्र यत्ते पवित्र यत्ते पवित्र मर्चिषि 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 यत्ते पवित्र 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 मर्चिषि अग्ने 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 विततमन्तरा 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 अग्ने विततमन्तरा अग्ने विततमन्तरा अग्ने विततमन्तरा अग्ने विततमन्तरा अग्ने विततमन्तरा अग्ने विततमन्तरा यत्ते पवित्रमर्चिषि यत्ते पवित्रमर्चिषि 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 अग्ने विततमन्तरा अग्ने विततमन्तरा यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा शुक्रेण देवदीज्यत अग्ने कृत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा शुक्रेण देवदीद्यत अग्ने कृत्वा क्रतुगुं रनो यत्
पवित्रमर्चिषि अग्ने विततमन्तरा शुक्रेण देवदीज्यत अग्ने क्रत्वा क्रतुगुं रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन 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 पुनीमहे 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 ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे उभाभ्याम् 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 देवसवितः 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 उभाभ्याम् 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 देवसवितः ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे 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 उभाभ्याम् देवसवितः उभाभ्याम् देवसवितः
सवितः ब्रह्मतेन पुनीमहे ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः उभाभ्यां देव सवितः ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण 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 सवेन च सवेन च सवेन च सवेन च सवेन च सवेन च पवित्रेण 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 सवेन च इदं ब्रह्म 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 पुनीमहे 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 इदं ब्रह्म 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 पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे पवित्रेण सवेन च इदं ब्रह्म पुनीमहे पवित्रेण सवेन च इदं ब्रह्म पुनीमहे पवित्रेण सवेन च इदं ब्रह्म पुनीमहे ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे
ब्रह्म तेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे शुक्रेण देवदीत्यत शुक्रेण देवदीद्यत अग्ने क्रत्वा क्रतुगुम्रनो अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे ब्रह्म तेन पुनीमहे उभाभ्यां देव सवितः उभाभ्यां देव सवितः पवित्रेण सवेन च पवित्रेण सवेन च इदं ब्रह्म पुनीमहे इदं ब्रह्म पुनीमहे शुक्रेण देवदीत्यत अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे ॐ हिरण्यवर्णासु च यः पावकायासु जातः कश्यपायास्मिन्द्रः अग्नेया गर्भन्दधिरे विरूपास्तान आपश्यग्युस्यो न भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यान्विते अवपश्यञ्जनानाम् मधुश्च्युतशुचयो याः पावकास्तान आपश्यग्युस्यो न भवन्तु यासां देवादिविकृण्वन्ति भक्षया अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्धन्ति शुक्रा स्तान आपश्यग्युस्यो न भवन्तु शिवेन मा चक्षुषा पश्यदा पश्यवया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निगुं रप्सुषदो हुवेवो मयि वर्चो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत पवित्रेण पुनाहि मा शुक्रेण देवदीत्यत अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे ॐ हिरण्यवर्णासु च यः पावकायासु जातः कश्यपो यास्विन्द्रः अग्नेया गर्भं दधिरे विरूपास्तान आपश्यग्यस्य न भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यञ्जनानान् मधुश्च्युतः शुचयो याः पावकास्तान आपश्यग्यस्य न भवन्तु
यासान् देवादिवि कृण्वन्ति भक्षय्य अन्तरिक्षे बहुधा भवन्ति या पृथिवीं वयसोन्दन्ति शुक्रास्तान अपश्यज्ञस्य न भवन्तु शिवेन मा चक्षुषा पश्यतापशिवया तनुवोपस्पृशतत्त्वचं मे सर्वाकुम् अग्निगुं प्रप्सुषतो हुवे भो वैवर्चो बलमोजो निदत्त पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्म तेन पुनीमहे उभाभ्याम् देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे हिरण्यवर्णासुजयः पावकायासु जातः कश्यपो यास्मिन्द्रः अग्नेया गर्भं दधिरे विरूपास्तान आपश्यज्ञस्य न भवन्तु या सागुं राजा वरुणो याति मध्ये सत्यामृते अपपश्यञ्जनानाम् मधुश्च्युतः शुचयो याः पावकास्तान आपश्यज्ञस्य न भवन्तु यासान् देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं वयसोन्दन्ति शुक्रास्तान आपश्यज्ञस्य न भवन्तु शिवेन मा चक्षुषा पश्यतापशिवया तनुवोपस्पृशतत्त्वचं मे सर्वाकुम् अग्निगुं प्रप्सुषतो हुवे भो महिवर्चो बलमोजो निदत्त पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद पवित्रेण पुनाहि मा शुक्रेण देवरीद्यत अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्याम् देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे।